ఓం శివాయ నమః మహేశ్వరాయ నమః శంభవే నమః పినాకినే నమః శశేఖరాయ నమః వామదేవాయ నమః విరూపాక్షాయ నమః గవర్ధినే నమః నీలలోహితాయ నమః శంకరాయ నమః శూలపాణే నమః గడ్వాంగినే నమః విష్ణువల్లభాయ నమః శిబివిష్టాయ నమః అంబికానాథాయ నమః శ్రీకంఠాయ నమః భక్తవత్సలాయ నమః భవాయ నమః శర్వాయ నమః త్రిలోకేశాయ నమః శ్రీకంఠాయ నమః శివప్రియాయ నమః ఉగ్రాయ నమః కవర్ధినే నమః కామారే నమః అంతకాసుర सूदनाय नमः गंगाधराय नमः ललाटाक्षाय नमः कालकालाय नमः कृपान्ते नमः भीमाय नमः परशुहस्ताय नमः मृगवाणे नमः जडाधराय नमः कैलासवासिने नमः कवचिने नमः खडोराय नमः त्रिपुरान्तकाय नमः वृषांगाय नमः वृषभारूढाय नमः भस्मोधूलितविग्रहाय नमः सामप्रियाय नमः स्वरमयाय नमः त्रयीमूर्ते नमः अनीश्वराय नमः सर्वज्ञाय नमः परमात्मने नमः सोमसूर्याग्निलोचनाय नमः हविषे नमः यज्ञमयाय नमः पंचवक्त्राय नमः सदाशिवाय नमः विश्वेश्वराय नमः वीरभद्राय नमः गणनाथाय नमः प्रजापते नमः हिरण्यरेदाय नमः दूरदर्शाय नमः गिरीशाय नमः गिरीशाय नमः मनखाय नमः भुजंगभूषणाय नमः वर्गाय नमः गिरिधन्युने नमः गिरिप्रियाय नमः कृत्तिवाससे नमः पुराधातये नमः भगवते नमः प्रमदादिवाय नमः मृत्युंजयाय नमः सूक्ष्मतनवे नमः जगद्व्यापिने नमः जगद्गुरवे नमः व्योमघेशाय नमः महासेनाय नमः जनकाय नमः चारुविक्रमाय नमः रुद्राय नमः भूतपतये नमः स्थाणवे नमः महिर्भुज्ञाय नमः दिगंबराय नमः अष्टमूर्ते नमः मजा जैत्रे नमः अपवर्गप्रदाय नमः अनन्ताय नमः तारकाय नमः परमेश्वराय नमः हर हर महादेव शंभो शंकर गौरीपतये ओम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः।